तस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरुवे नमः। अर्जुनविषादयोगः प्रथमोऽध्यायः। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः मामकाः पाण्डवाश्चैव किं कुर्वत सञ्जय। सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकं दुर्योधनस्तदा आचार्यमुपसंगम्य राजा वचनमब्रवीत्। पश्येतां पाण्डवपुत्राणाम् आचार्यमहतीं च मूढं द्रुपदपुत्रेण शवशिष्येन धीमता भक्तशूरा महेश्वास भीमार्जुनसमायुधि युद्धानो विराटश्च द्रुपदश्च महारथः केतुचैकितानः काशीराजस्य वीर्यवान् पुरुजित् कुन्तिभोजस्य सायव्यस्य नरपुङ्गवः गावण्यस्य विक्रान्त उत्तमोदस्य वीर्यवान् सौभद्रो द्रौपदेयस्य सर्व एव महारथः। अस्माकं तु विशिष्टाये कानिबोध द्विजोत्तम नायका मम सैन्यस्य सन्यातन्तां ब्रवीमि ते। भवान् भीष्मस्य कर्णस्य कृपस्य महतीं च यः अश्वत्थामा विकर्णस्य सौमदत्तिस्तदैव च अन्ये